ॐ जवाकुसुमशङ्काशं काश्यपीयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। ॐ जवाकुसुमं शङ्काशं काश्यपेयं महादुतिं धन्वन्तरिं सर्वपापगुणो प्रणतोऽस्मि दिवाकरम्। जय सूर्याय नमः। जय सूर्याय नमः। सूर्यदेव कृपा करो प्रभु।